नमस्कारः प्रिय छात्राः अत्र संस्कृत कक्षायां भवतां सर्वेषां स्वागतम्। अहम् अग्निमित्र शास्त्री, मया सह वर्तते कृपाशंकर जाट महोदयः। विद्यार्थिनः, अद्य वयं षष्ठी कक्षायाः षड्विंशं पाठं पठिष्यामः। स अस्ति व्यावहारिक शब्दाः वृत्तिकाराः। छात्राः, अस्मिन् पाठे वयं व्यावहारिक शब्दानां अध्ययनं करिष्यामः। येषां शब्दानां प्रायशः अस्माकं व्यवहारे प्रयोगः भवति, तेषां शब्दानां अत्र वयं विस्तृतरूपेण अभ्यासं करिष्यामः। प्रियछात्राः, अस्मिन् पाठे ये व्यवहारिक शब्दा सन्ति ते वृत्ति संबंधिन सन्ति, अस्मात् वृत्तिकारा शब्दानां विषये वयम् अत्र जानीमः। वृत्तिः अर्थात् आजीविका। कोऽपि जनः याम आजीविकां स्वीकृत्वा स्वकीयं जीवनं यापयति, स जन स सा आजीविका तस्य वृत्तिः। वृत्तिं कारयति इति वृत्तिकारः, अर्थात् याम आजीविकां स्वीकृत्य जीवनं जीवति। अत्र समाजे सामान्यतः प्रचलितानां वृत्ति अनुसारं अत्र व्यावहारिक शब्दाः दीयन्ते। प्रिय विद्यार्थिनः, अत्र वयं वृत्तिकाराः के भवन्ति, तेषां व्यावहारिक शब्दानां वाक्येषु संभाषणे प्रयोग कथं भवति, आगच्छ वयम् अध्ययनं कुर्मः। अस्माकं सर्वप्रथमः शब्दः अस्ति चित्रकारः, अर्थात् यः चित्रं करोति स चित्रकारः। चित्रकार वाक्यप्रयोगः, चित्रकारः चित्रनिर्माणं करोति। भारवाह, भार ढोने वाला, हिंदी भाषायां सामान्यतः कुली इति कथ्यते। वाक्यप्रयोगः, भारवाह काष्ठं नयति। नर्तकः, नर्तक नाचने वाला। वाक्य प्रयोग है, नर्तकः राजभवने नृत्यति। सैनिकः, सैनिक, सैनिकः राष्ट्ररक्षायै युद्धं करोति। कर्मकरः, कर्मचारी। वाक्य प्रयोग है, कार्यालये कर्मकरः कार्यं करोति। लिपिकारः, लिपिक। वाक्यप्रयोगः, लिपिकारः सुन्दरं लेखं लिखति, अथवा लिपिकारः सुन्दरं लिखति। नटः अभिनेता। वाक्यप्रयोगः, नटः चलचित्रे अर्थात फिल्म इत्यत्र अभिनयं करोति। धीवरः मछुआरा। धीवरः मत्स्यान् पाशे बध्नाति। सुवर्णकारः सुनार। सुवर्णकारः आभूषणं
रचयति। मालाकारः, मालाकार अथवा माली। वाक्य प्रयोगः, मालाकारः पुष्पमालां ग्रंथति। प्रिय विद्यार्थिनः, एतेषां सर्वेषां शब्दानां स्त्रीलिंग रूपाणि इकारान्तानि भवन्ति, यथा चित्रकारी, भारवाही, नर्तकी, सैनिकी, कर्मकरी, लिपिकारी, नटी, धीवरी, सुवर्णकारी, मालाकारी। अत्र समाजे प्रचलित वृत्तीनां प्रदर्शनं वर्तते। आगच्छ, अग्रे अपि अस्माकं पाठे बहवः शब्दाः सन्ति वृत्तिसम्बन्धिनः, आगच्छ वाक्यप्रयोगपूर्वकं तेषाम् अभ्यासं कुर्मः। आपणिकः, दुकानदार। आपणिकः व्यापारं करोति। विक्रेता, बेचने वाला, किसी भी वस्तु को बेचने का कार्य करता है। वाक्य प्रयोग है, विक्रेता वस्तुं विक्रीणाति। गोपालकः, ग्वाला। गोपालकः गाम पालयति। सेवकः, सेवक। सेवकः गृहे कार्यं करोति। अध्यापकः, अध्यापक। अध्यापकः विद्यालये पाठयति। लेखकः, लेखक। लेखकः निबंधं लिखति। कृषकः, किसान। वाक्य प्रयोग है, कृषकः कृषि कार्यं करोति। प्रबंधक, प्रबंधक। मैनेजर इति। वाक्य प्रयोग है, प्रबंधकः वित्तकोषे प्रबंधक कार्यं करोति। पाचकः, रसोइया। पाचकः महान से भोजनं पचति। चालकः, चालक, ड्राइवर। वाक्य प्रयोगः, चालकः कारयानं चालयति। आरक्षकः, सिपाही, पुलिसकर्मी। वाक्य प्रयोग है, आरक्षकः चोरात रक्षति। अर्चकः, पूजा करने वाला, पुजारी। अर्चकः मंदिरे पूजयति। प्रिय छात्रा, एतेषां शब्दानां स्त्रीलिंग रूपाणि इकायुक्तानि भवन्ति, अर्थात पुल्लिंग शब्दे इका योजनेन स्त्रीलिंग रूपाणि भवन्ति, यथा आपण, आपणिकः, इका योजनेन आपणिका। विक्रयिका, गोपालिका। सेविका, अध्यापिका। लेखिका, कृषिका। प्रबंधिका, पाचिका। चालिका, आरक्षिका, अरचिका। छात्राः, एतेषां व्यवहारिक शब्दानां युष्माभिः अधिकाधिकं वाक्येषु प्रयोगं करणीयं, तथा च संभाषणे, संस्कृत संभाषणे एतेषां शब्दानां प्रयोगाभ्यासः
करणीयः। तथा च अधिकाधिक व्यावहारिक शब्दानां चयनं कृत्वा स्वकीय शब्दकोशः वर्धनीयः। अस्तु, पुनर्मिलामः, धन्यवादः।